Prasida Bhagavan Vilokayamana Jadam Janamimam Tvadeka Sharanam. Tanoti Tanutaha Tanvanti Tanoshi Tanutaha Tanutha Tanomi Tanuvaha Tanumaha. Atanot Atanutam Atanvan Atanoho Atanutam Atanuta Atanavam Atanuva Atanuma. Tanotu Tanutam Tanvantu Tanu Tanutam Tanuta Tanavani Tanavava Tanavama. Tanuyat Tanuyatam Tanuyuhu Tanuyaha Tanuyatam Tanuyata Tanuyam Tanuyava Tanuyama. Tanute Tanvate Tanvate Tanushe Tanvate Tanudhve Tanve Tanuvahe Tanumahe. Atanuta Atanvatam Atanvata Atanutaha Atanvatam Atanudhvam. Atanvi Atanuvahi Atanumahi. Tanutam Tanvatam Tanvatam Tanushva Tanvatam Tanudhvam. Tanavai Tanavavahai Tanavamahai. Tanvita Tanviyatam Tanviran Tanvithaha Tanviyatham Tanvidhvam. Tanviya Tanvivahi Tanvimahi. Krinati Krinitaha Krinanti Krinasi Krinitaha Krinitha Krinami Krinivaha Krinimaha. Akrinat Akrinitam Akrinan Akrinaha Akrinitam Akrinita Akrinam Akriniva Akrinima. Krinatu Krinitam Krinantu Krinihi Krinitam Krinita Krinani Krinava Krinama.
क्रीनीयात् क्रीनीयाताम् क्रीनीयुः क्रीनीयाः क्रीनीयातम् क्रीनीयात् क्रीनीयाम् क्रीनीयाव क्रीनीयाम क्रीणीते क्रीणाते क्रीणते क्रीणीषे क्रीणाथे क्रीणीध्वे क्रीणे क्रीणीवहे क्रीणीमहे अक्रीणीत अक्रीणाताम् अक्रीणत अक्रीणीथाः अक्रीणाथाम् अक्रीणीध्वम् अक्रीणि अक्रीणीवहि अक्रीणीमहि क्रीणीताम् क्रीणाताम् क्रीणताम् क्रीणीष्व क्रीणाथाम् क्रीणीध्वम् क्रीणै क्रीणावहै क्रीणामहै क्रीणीत क्रीणीयाताम् क्रीणीरन् क्रीणीथाः क्रीणीयाथाम् क्रीणीध्वम् क्रीणीय क्रीणीवहि क्रीणीमहि रुणद्धि रुन्धः रुन्धन्ति रुणत्सि रुन्धः रुन्ध रुणध्मि रुन्ध्वः रुन्ध्मः अरुणत् अरुन्धाम् अरुन्धन् अरुणः अरुणत् अरुन्धम् अरुन्ध अरुणधम् अरुन्ध्व अरुन्ध्म रुणद्धु रुन्धाम् रुन्धन्तु रुन्धि रुन्धम् रुन्ध रुणधानि रुणधाव रुणधाम रुन्ध्यात् रुन्ध्याताम् रुन्ध्युः रुन्ध्याः रुन्ध्यातम् रुन्ध्यात रुन्ध्याम् रुन्ध्याव रुन्ध्याम रुन्धे रुन्धाते रुन्धते रुन्से रुन्धाथे रुन्ध्वे रुन्धे रुन्ध्वहे रुन्ध्महे अरुन्ध अरुन्धाताम् अरुन्धत अरुन्धाः अरुन्धाथाम् अरुन्ध्वम् अरुन्धि अरुन्ध्वहि अरुन्ध्महि
रुन्धाम रुन्धाताम रुन्धताम रुन्स्व रुन्धाथाम रुन्ध्वम् रुणधै रुणधावहै रुणधामहै रुन्धीत रुन्धीयाताम् रुन्धीरन् रुन्धीथाः रुन्धीयाथाम् रुन्धीध्वम् रुन्धीय रुन्धीवहि रुन्धीमहि एवं मया श्रुतम् एकस्मिन् समये भगवान् राजगृहे विहरति स्म गृध्रकूटे पर्वते महता भिक्षुसङ्घेन सार्धमर्धत्रयोदशभिर्भिक्षुशतैः तत्र खलु भगवान् जयमतिं बोधिसत्त्वम् आमन्त्रयते स्म पुण्यार्थिकेन जयमते कुलपुत्रेण कुलदुहित्रा वा तथा गताः पूजयितव्याः प्रज्ञार्थिकेन श्रुतेऽभियोगः करणीयः भोगार्थिकेन त्यागो ब्रहीतव्यः स्वर्गार्थिकेन शीलं रक्षितव्यम् रूपार्थिकेन क्षान्तिर्भावयितव्या प्रतिभार्थिकेन गुरुषु गौरवं कर्तव्यम् सुखार्थिकेन सर्वपापानि परिवर्जयितव्यानि ध्यानार्थिकेन योनिषो मनसिकारो बहुलेन भावयितव्यः सर्वसत्त्वानां सुखार्थिकेन बोधाय चित्तम् उत्पादयितव्यम् मञ्जुस्वरार्थिकेन सत्यवादिता भावयितव्या धर्मार्थिकेन कल्याणमित्राणि सेवितव्यानि शमथार्थिकेनासंसर्गो बहुलेन भावयितव्यः विपश्यनार्थिकेन शून्यताप्रत्यवेक्षणा बहुलेन भावयितव्या सर्वगुणार्थिकेन त्रीणि रत्नानि पूजयितव्यानि इदमवोचद् भगवान् आत्मना जयमतिर्बोधिसत्त्वो महासत्त्वस्ते च भिक्षवो बोधिसत्त्वा सा च सर्वावती पर्षत् सदेवमानुषासुरगन्धर्वश्च लोको भगवतो भाषितम् अभ्यनन्दन् इति आर्य जयमतिपरिपृच्छासूत्रम् अष्टमं समाप्तम्।